ॐ अथ श्रीमृत्युभयनाशनकारी शिवकवचम् विनियोगः। ॐ अस्य श्रीशिवकवचस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्रीसदाशिवो महारुद्रो देवता, ह्रीं शक्तिः, रं कीलकं, श्रीं ह्रीं क्लीं बीजं। मम महामृत्युभयनाशन विनियोगः। ॐ वन्दे देवौमापतिं सुरगुरुं, वन्दे जगत कारणं, वन्दे पन्नगभूषणं मृगधरं, वन्दे पशूनां पति, वन्दे सूर्यशशाङ्कवह्निनयनं, वन्दे मुकुन्दं प्रियं, वन्दे भक्तजनाश्रयं च वरदं, वन्दे शिवं शङ्करम्। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सकलतन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदुराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकगुरवे सकललोकैकनिधये सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकललोकवरप्रदाय सकलदुःखार्तिभञ्जनाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिवासाय निराभसाय निरामयाय निरन्तराय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निषङ्गाय निर्मलाय निर्गुणाय निरुपमविभवाय निराधराय नित्यशुद्धपरिपूर्णसच्चिदानन्दाय परमशान्तप्रकाशतेजरूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव कालभैरव कल्पान्त भैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमर शूल चाप बाण गदा शक्ति भिन्दिपाल तोमर मूषण मुद्गर मृग परशु पाश परिग भुषुण्डि शतघ्नि चक्रायुध भीषण कर सहस्रमुख द्रंष्टा कराल विकटाटहास विस्फारित ब्रह्मांड मंडल नागेन्द्र कुंडल नागेन्द्र वलय नागेन्द्र हार नागेन्द्र चरमधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर वृषवाहन विषभूषण विश्वरूप विश्वतमुखो सर्वतो रक्ष माम्। ॐ ज्वल ज्वल महामृत्युंजय अपमृत्युभयं नाशय नाशय रोगभयं मुश्चादयोश्चादय विषसर्पभयं समय समय रक्षंसि विभीषय विभीषय चौरान् मारय मारय मम शत्रुन् उच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वङ्गेन विपोथय विपोथय मुसळेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय भूतान् विद्रावय विद्रावय कुष्माण्डवेतालमारीचिगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय माम् अभयं कुरु कुरु वित्रस्तं ममाश्वासय श्वासय नरकभयान् मामुद्धर उद्धर महामृत्युभयान् मां सञ्जीवय सञ्जीवय क्षुत्तृभ्यां मम प्यायया दुःखातुरं ममानन्दयानन्दय श्रीशिवकवचेन ममाच्छादय छादय त्र्यम्बक परमशिव नमस्ते नमस्ते महारुद्राय। ॐ नमो भगवते भगवन विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीरुद्राय नमो नमः। हरिः ॐ श्रीगुरुभ्यो नमः। रुद्रार्पणमस्तु। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः स तु देवशतमाप्नोति सर्वं सिद्धिमाप्नोति। श्रीगुरुभ्यो नमो नमः।